दुर्गा सप्तती प्रथमोध्याय मधुकटभवधो नाम प्रथमोध्याय प्रथम प्रथमचरित्रे ब्रह्म ऋषि महाकाी छंद नन्दक्ति रक्तद्ति का श्री महाकाली महा प्रीत्यर्दे प्रथम चरित्र जपे विनियोगः ध्यानम खड्गक्र गदेशु चाप परिघाशल भुषुंडीं शि शखं सन्दतीं करस्त्रीनयना सर्वांगूषावृता नीलाश्मीर्तिमा पादशकां सहािकां यामस्तौ स्विते हरौ कमलजो हंत मधुं कैटभम ओं नमश्चंडिकाय ओं ऐं मकंडेय उवाच ಸಾವರ್ಿ ಸೂರ್ಯತನಯೋ ಯೋಮನು ಕಥ್ಯತೆಷ್ಟ ನಿಶಾಮಯ ತದುತ್ಪತ್ತಿರಗದೋ ಮಮ್ಮ ಮಹಾನ್ ಯಥಾನ್ವಂತರಾಧಿ ಸ ಬೂವ ಮಹಾಭಾ ಸಾವರ್ಸ್ತನೋ ರವೆ ಸ್ವಾಚಿಷೇಂತರೆ ಪೂರ್ವ ಚೈತ್ರವಂಶಸುಭವ ಸುರಥೋ ನಾಮ ಕ್ಷಿತಿಮಂಡಲೇ ತಾಲಯತ ಸಮ್ಯಕ್ ಪ್ರಜಾ ಪುತ್ರ ವೌರಸನ್ ಬೂವು ಶತ್ರುವೋ ಭೂಪ ತಸ್ಯ ಸೈರಭವದ ಮತಿ ಮತಿಪ್ರಬಲ ದಂಡಿ ನೂನೈರಿ ಸ ತೈರ್ಯುಧೇ ಕೋಲಾಧ್ವಂಸಿರ್ಜಿ ತಪುರ ಮಾಯತೋ ನಿಜ ದೇಶ ಆಕ್ರಾಂತ ಸ ಮಹಾಭಾಸ್ತೈಸ್ತಾ ಪ್ರಬಲಾರಿ ಅಮತ್ಯೈರ್ಬಲೀರ್ದುಷ್ಟೈದು कोशो बल चापृत तरापुर तत तथो मृगया व्याजन हृतस्वाम्य स हयमारुह्य जगाम गहनम सतत्राश्रमद्राक्षीजवर्यधस प्रशाश्वापदाकर्ण मुनिशिष्योपोभित तस्थित स कालम च तेन सत्कृत ಇತಶ್ಚೇತ ವಿಚರಸ್ತುನಿಶ್ರಮ ಸೋಚಿಂತಯತ್ತಮೃಷ್ಟಚೇತನ ಮತ್ಪೂರ್ವೈ ಪಾಲಿತಮೂರ್ವಯ ಹೀನಿ ಮದ್ವೃತ್ತೈಸ್ತೈರಸದೃತ್ತೈರ್ರಧರ್ಮ ಪಾಲಯ ತೇನ ಜಾನೆ ಸಧಾನೋ ಮೇ ಶೂರ ಹಸ್ತಿ ಸದಾ ಮದ ಮಮ ವೈರಿವಶಂ ಯಾತ ಕಾನ್ಭೋಗಾನುಪಪ್ಸ ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिम् ध्रुवम् तेऽद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततम् व्ययम् सञ्चितस्तुतिदुःखेन क्षयम् कोशो गमिष्यति एतच्चान्यच्च सततम् चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकम् ददर्श सः स पृष्टस्तेन कस्त्वम् भो हेतुश्च गमनेऽत्र कः सशोक इव कस्मात्वं दुर्मना इव लक्ष्यसे वचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच स वैश्य प्रश्रयावनतो नृपम् वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनाम् कुले पुत्रदारेरस्त धनलोभाद साधु विहीनच्चनदारे इर वनम वनम्यागत दुखी सोहम सो वेदी पुत्रण कुशलाकुशलामिकवृत्ति स्वजना चाराण चात्र संस्थित किं नु तं गृह क्षेम्क्षेमं किन्नु सांप्रतम कथम ते किन्नु सद्वृत्ता दुर्वृत्ता किन्नु मे सुताजोवाच यो भवाध पुत्रदारादिर्दन्युभवत स्नेहमुब्नासं वैश्य प्राह एवेत भास्मगत किं किंकोमी न बध्नाति मम निता मन आइ संत्यज्जर पितृस ने हम धन लुप्दय ने राक्रुता पतिस्वजना हार्दम चा हार्दी तेश्वेवा में कि मे तन्ना विजानामी जानन महामते यत्प्रेमा प्रवनम चित्तम विगुने श्वपि बंदुषु तेश्याम क्रुते निश्वासो दौर च जायते कारों किं किम यन्ना मनस्तेश्व प्रीतिशु मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतम् मुनिम् समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तु तौ यथान्यायम् यथार्हम् तेन संविदम् उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्यपार्थिवौ राजोवाच भगवंस्त्वामहं प्रष्टुमिच्छाम्येकम् वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय तताम् विना ममत्वं गत्त राज्यस्य राज्याङ्गेश्वः किलेश्वपि जानतोपि यथाज्ञस्य किमे अयम च निकृतः पुत्रैर्दारैर्वृत्तयस्तत्ौजितः स्वजनेन च संत्यक्तस्तेषु हारदी तथाप्यति एवमेष तथाहं च द्वादवक्त्यन्तदुःखितो दृष्टोषे विषय मम्वाकृष्ट मनसौ तत्कन्महाग यमोह ज्ञानोरपी मैं च विवेकांद से मूढ़ता ऋषिवाच ज्ञानमस्ति समस्या जनो गोचरे विषयाच महाभाग याति चं पृथक पृथक दिवांधा प्राणिना केचित् केचि रात्रा वंदास्त परे केचित् दिवात तथा रात्राव प्राणिनस तुल्य दृष्टया ज्ञानिनो मनुजः सत्यम् किं तुते नहि केवलम् यतो हि ज्ञानिनः सर्वे पशु पक्षी मृगादयः ज्ञानम् च तन्मनुष्यानाम् यत्तेषां मृगपक्षिनाम् मनुष्यानाम् च यत्तेषां तुल्यमन्यत्तको भयोः ज्ञाने पि सत्य पश्यतान पतगान चावचंचुषु कनमोक्षाद्रुतान मोहत पीडय पी क्षुधा शुधा मानुषा मनुजव्याघ्र साबिलाशा सुतान प्रति लोभाद प्रतिपकारायन अनवेतान कीम न पश्यसि तथा पि ममतावर्ते मोहगर्ते निपातिता महामाया प्रभावेन समसारस्तितिकारिना तन्नात्र विस्मय कार्यो योग निद्रा पते महामाया हरेश्चैषा तया सो्यते जगत् ज्ञाना सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते जगदे जगदेतराचर सैषा प्रसन्ना वरदान भवति मुक्तये सा विद्या परमा मुक्तये हेतु भूता सनातनि संसार बन्ध हेतुश्चैव सर्वेश्वरेश्वरी राजोवाचा भगवन काहि सा देवी महामायेति याम भवान् द्रवीति कथं उत्पन्ना सा कर्मास्याश्च किं द्विजा यत् प्रभावा च सा देवी यत् स्वरूपायदुभव तत्सर्व श्रोतम्छा तत्व ब्रह्म विदा वर ऋषिवाच नित्यव सा जगन्मूर्तिस्तया सर्विद ततम्। तथा तत्समुत्पत्तिर्बुधा शूयता मम देवा कार्य सिद्ध्यथ मिर्भवती सा यदा तदा लोके सा निप्यधीये योग निद्रा यदा विष्णुर्जगते कर्णवीते आस्थीय कल्पान्ते कल्पन्ते प्रभु तदा द्वावसुर घोरौ विख्यातौ मधुकैटभ विष्णुकर्णमलोत हंत ब्रह्मादत स नाभिकमे विष्णु स्थित ब्रह्म प्रजापति तावसुरौ तावसुर चौभ्रऊ च जनार्दनम् तुष्ट निद्रांताग्रहृदय स्थित विबोधनार्थय हरेर् हरिनेता विश्व जगद्धात्रीं स्थितिंहार कारिणी निद्रा भगवतीं विष्णुरुला तेजस प्रभु ब्रह्मोवाच स्वाहां स्वदावि वषटकार स्वरात् सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका मात्रा स्थिता अर्धमात्रा स्थिता नित्यायानुच्चार्याविशेषतः त्वमेव संध्या सावित्री त्वं देवि जननी परा त्वयैतद्धार्यते विश्वं त्वय सृज्यते जगत् पाल्यते देवि त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा रूपांते जगतोस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्वुत्रय विभा कामहारात्रिर्मोहरात्रि दारुणा वस्वीरी ह्रीस्व बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्व शांति क्षातिर खड्गिनी शूलिनी घोरा गदिनी चक्रिनी तथा शंखिनी चापिनी परिघायुधा सौम्या सौम्यतराशेष सौम्येभ्यस्त सुंदरी परापराण परमेश्वरी परमेरी यवचिवस्तु सदसदिमिके तस्य सर्वस्य या शक्ति सा त्वं किं स्तूयसे मया यया त्वया जगत श्रष्टा जगत पाताति यो जगत सोपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णु शरीर ग्रहण महमीशान एव कारितास्ते यतो तस्त्वं कह स्तोतुं शक्तिमान भवेत् सा त्वमित्थं प्रभावै स्वैरुदारैर्देवी संस्तुता मोहयैतौ दुरादर्शावसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युता लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णोः प्रबोधनार्धाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका निर्गम्य दर्शने तस्थ ब्रह्मणो व्यक्तजन्मन उत्तौ जगन्नाथ स्त मुक्तौ जनादन एशयना सदृशे चौ मधुकटभौ दुरात्मतिवीयपराक्रमौ क्रोधरक्नावत्तु ब्रह्मण जनिद्यमौ सय भगवान भगवान् पंचवर्ष सहस्राणि बाहु प्रहरणो विभु तवप्यतिबलोन्मत्त महामाया विमोहित उक्तवत वरोस्मत् तो व्रियतामी केशव श्री भगवाच भवेतामद्य मे तुष्ट मम वध्यावु भावी किमन वरेनात्र एतावृद्धि वृत्त मम ऋषिवाच तदा जगत। ताभ्याम गदितो भगवान भगवान्कमेक्षण आवाम जहिन्न सलिलेन सलिल पीप्लुता ऋषिवाच तथेतुक्ता भगवता शंखचक्रगदावृता कृत्वा चक्रेण वैचिन्ने जघने शिवसी तय एमेशा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्यादेव्यास्तु देव्यास्तु वदामि ते ऐम् ॐ जय जय श्री श्रीस्वस्ति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमहात्म्ये मधुकैटभवधो नाम प्रद्मोऽध्यायः आहुति ओम हेम सांगायै सायुधायै सशक्तिकायै सपरिवाराय सवाहनाय एम बीजादिष्टायै महाकालिकायै महाअहुतिम समर्पयामि नमः स्वाहा इति देवी महात्म्य मधुकैटाववदो नाम प्रमोदयय संपूर्णम्